श्रीमद् वाल्मीकि रामायणं किष्किंधाकांडं द्वादशः सर्गः सप्ततालपूर्वं रसातलं निर्भिद्य पुनरागत्य तूनौ प्रविशन्तं रामेशुं विलोक्य विस्मितः सुग्रीवो रामं प्रशंसन् वालिहननं प्रार्थयते। वालिना योद्धुं सुग्रीवं प्रेषयन् रामः स्वजनो वृक्षमूले निलीनस्ततौ। सुग्रीवाह्वानम् असहमानेन वालिना प्रवृत्तयुद्धे ततो विशेषानवबोधत् रामेण वालिनी शरमोक्षणात् भग्नबलः सुग्रीवः पलाय ऋषिमूकं प्राप तदंतिकं प्राप्तो रामो वालिवधाकरणे कारणं प्रदर्श्य सुग्रीवम् आश्वासयन् वालिना पुनर्योद्धुं समनाह यदतो राम प्रचोदितो लक्ष्मणः प्रत्यभिज्ञानाय पुष्पितां गजपुष्पीमुत्पाट्य सुग्रीवग्रीवायां बबन्द। एतच्च वचनं श्रुत्वा सुग्रीवस्य सुभाषितं प्रत्ययातं महातेजा रामो जग्राह कार्मुकं सगृहीत्वा तनुर्घोरं शरमेकं च मानदः सालमुद्दिश्य चिक्षेप पूरयन् स स्वैर्दशः रथैरवैर्दशः सविसृष्टो बलवता बाणस् स्वर्ण परिष्कृतः बित्वा तालान् गिरिप्रस्थं सप्तभूमिं विवेशः सायकस्तु मुहूर्तेन तालान् बित्वा महाजवः निष्पत्य च पुनस्तूनं तमेव प्रविवेशः तान् दृष्ट्वा सप्त निर्भिन्नान् सालान् वानर पुङ्गवः रामस्य शरवेगेन विस्मयं परमं गतः समूर्ध्ना न्यपतद्भूमौ प्रलम्बीकृतभूषणः सुग्रीवः परमप्रीतो राघवाय कृताञ्जलिः इदं चोवाच धर्मज्ञं कर्मणा तेन हर्षितः रामं सर्वास्त्रविदुषां श्रेष्ठं शूरमवस्थितं सेन्द्रानपि सुरान् सर्वान् त्वं बाणैः पुरुषशभ समर्थ समरे हन्तुं किं पुनर्वालिनं प्रभो येन सप्त महाताला गिरिर्भूमिश्च धारिताः बाणैर्नैकेन काकुत्स्थ रथस्थातो ते कोरणाग्रतः अद्य मे विगत शोकः प्रीतिरद्य परा मम सुहृदं त्वां समासाद्य महेन्द्रवरुणोपमम् तमद्यैव प्रियार्थं मे वैरिणं भ्रातृरूपिणं वालिनं जहि काकुत्स्थ मया बद्धोभयमञ्जलिः। ततो रामः परिष्वज्य सुग्रीवं प्रियदर्शनं प्रत्युवाच महाप्राज्ञो लक्ष्मणानुगतं वचः अस्माद् गच्छाम किष्किन्धां क्षिप्रं गच्छ त्वमग्रतः गत्वा चाह्वय सुग्रीव वालिनं भ्रातृगन्धिनं सर्वे ते त्वरितं गत्वा किष्किन्धां वालिनः पुरीं वृक्षैरात्मानमावृत्य ह्यतिष्ठान् गहने वने सुग्रीवो अप्यनदर्शदो घोरं वालिनो ह्यानकारणात् गाढं परिहितो वेगानादैर्बिन्दन् निवाम्बरम् तं श्रुत्वा निनदं राधु क्रुद्धो वाली महाबलः निष्पपात सुसंरम्भो भास्करोऽस्तटादिव ततस्तुमुलं युद्धं वालिसुग्रीवयोरभूत् गगने ग्रहयो घोरं बुधाङ्गारकयोरिव तलैरशनिकल्पैश्च वज्रकल्पैश्च मुष्टिभिः जघ्नतु समरे न्योन्यं भ्रातरौ क्रोधमूर्छितौ। ततो रामो धनुष्पाणि स्थावुभौ समुदैक्षत अन्योन्यसदृशौ वीरावुभौ देवा विवाश्विनौ यन्नावगच्छत् सुग्रीवं वालिनं वापि राघवः ततो न कृतवान् बुद्धिं मोक्तुमन्तकरं शरम्।
एतस्मिन् अन्तरे भग्नः सुग्रीवस्तेन वालिना अपश्यन् राघवं नाथं ऋष्यमूकं दुध्रुवे क्लान्तो रुधिरसक्ताङ्गः प्रहारै जर्जरीकृतः वालिना अभिद्रुतः क्रोधात् प्रविवेश महावनं तं प्रविष्टं वनं दृष्ट्वा वाली शापभयात् ततः मुक्तो ह्यसि त्वमित्युक्त्वा स निवृत्तो महाबलः राघवोऽपि सह भ्रात्रा सह चैव हनुमता तदेव वनमागच्छत् सुग्रीवो यत्र वानरः तं समीक्षागतं रामं सुग्रीव सह लक्ष्मणं हीमान् दीनमुवाचो चेदं वसुधामवलोकयन् आह्वयस्वेति मामुक्त्वा दर्शयित्वा च विक्रमं वैरिणा घातयित्वा च किमिदानीं त्वया कृतं तामेव चे वेलां वक्तव्यं त्वया राघव तत्त्वतः वालिनं न निहन्मीति ततो नाहामितो व्रजे तस्य चैवं ब्रुवाणस्य सुग्रीवस्य महात्मनः करुणं दीनया वाचा राघवः पुनरब्रवीत् सुग्रीव श्रूयतां तात क्रोधश्च व्यपनीगतां कारणं येन बाणोऽयं समयात् न विसर्जितः अलङ्कारेण वेषेण प्रमाणेन गतेन च त्वं च सुग्रीववाली च सदृशौ रत परस्परम् स्वरेण च वच्चसा चैव प्रेक्षितेन च वानर विक्रमेण च वाक्यैश्च व्यक्तिं वां नोपलक्षये ततोऽहं रूपसादृश्यान् मोहितो वानरोत्तम नोत्सृजामि महावेगं शरं शत्रुनिबर्हणं जीवितान्तकरं घोरं सादृश्यात्तु विशङ्कितः मूलगातो ननौ स्याद्धीदु द्वयोरिति घृतो मया त्वयि वीरविपन्नेहि अज्ञानान् लाघवान् मया मौढ्यं च मम बाल्यं च ख्याति ख्यापितं स्यात् कपीश्वर हत्ता भयवदो नाम पातकं महद् अद्भुतम् अहं च लक्ष्मणश्चैव सीता च वरवर्णिनी त्वदधीना वयं सर्वे वनेऽस्मिन् शरणं भवान् तस्माद्दुध्यस्य भूयस्त्वं मा शङ्कीश्च वानर एतन्मुहूर्ते तु मया पश्य वालिनमाहवे निरसस्तमि शुणैकेन चेष्टमानं महीतले अभिज्ञानं कुरुष्व त्वम् आत्मने वानरेश्वर येन त्वामभिजानीयां द्वन्द्वयुद्धमुपागतम् गजपुष्पीमिमां पुल्लामुत्पाट्य शुभलक्षणां कुरुलक्ष्मणकण्ठेस्य सुग्रीवस्य महात्मनः ततो गिरितटे जातात् उत्पाड्य कुसुमायुतां लक्ष्मणो राजपुष्पीं तां तस्य कण्ठे व्यसर्जयत् सतया शुशुभे श्रीमान् लतया कण्ठसक्तया विपरीत इवाकाशे सूर्यो नक्षत्रमालया मालयेव वलाकानां ससन्ध्य इव तोयदः विभ्राजमानो वपुषा रामवाक्यम् असमाहितः जगामसः रामेण किष्किन्धां पुनरापसः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे द्वादशः सर्गः।